ललिता सहस्रनामस्तोत्रम्। ध्यानम्। अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशपुष्पबाणचापाम् अणिमादिभिरामृतां मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्तां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्देम पद्माम्बराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानीं श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्रीम्। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपासाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकळङ्काभमृगनाभिविशेषका वदनस्मरमाङ्गल्यगृहतोरणचिल्लिका वक्त्रलक्ष्मीपरीवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभनासा दण्डविराजिता ताराकान्तितिरस्कारिनासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगळीभूततपनोडुपमण्डला पद्मरागशिलादर्श परिभाविकपोलभूः नवविद्रुमबिम्बश्रीन्यक्कारिरदनच्छदा शुद्धविद्याङ्कुराकार द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदसमाकर्षद्दिगन्तरा निजसल्लापमाधुर्यविनिर्भर्त्सितकच्छपी मन्दस्मितप्रभापूरमज्जत्कामेशमानसा अनाकलितसादृश्यचुबुकश्रीविराजिता कामेशबद्धमाङ्गल्यसूत्रशोभितकन्धरा कनकाङ्गदकेयूरकमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वरप्रेमरत्नमणिप्रतिपणस्तनी नाभ्यालवालरोमालिलताफलकुचद्वयी लक्ष्यरोमलताधारता समुन्नेयमध्यमा स्तनभारदळन्मध्यपट्टबन्धवलित्रया अरुणारुणकौसुम्भवस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरसनादामभूषिता कामेशज्ञातसौभाग्यमार्दवोरुद्वयान्विता माणिक्यमकुटाकारजानुद्वयविराजिता इन्द्रगोपपरिक्षिप्तस्मरतूणाभजङ्घिका गूढगुल्फाकूर्मपृष्ठजयिष्टुप्रपदान्विता नखदीधितिसञ्छन्न नमज्जनतमोगुणा पदद्वयप्रभाजालपराकृतसरोरुहा सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराळी मन्दगमना महालावण्यसेवदिः सर्वारुणानवद्याङ्गी सर्वाभरणभूषिता शिवकामेश्वराङ्कस्था शिवा स्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घातस्तूयमानात्मवैभवा भण्डासुरवधोद्युक्तशक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरव्रजसेविता अश्वारूढाधिष्ठिताश्वकोटिकोटिभिरावृता। चक्रराजरथारूढ सर्वायुध परिष्कृता। गेयचक्ररथारूढ मन्त्रिणी परिसेविता। गिरिचक्ररथारूढ दण्डनाथा पुरस्कृता। ज्वालामालिनिका क्षिप्त वह्नि प्राकार मध्यगा। भण्डसैन्यवधोद्युक्त शक्ति विक्रमहर्षिता। नित्या पराक्रमाटोपनिरीक्षण समुत्सुका। भण्डपुत्रवधोद्युक्त बाला विक्रमनन्दिता। मन्त्रिण्यम्बा विरचित विषङ्गवधतोषिता। विशुक्रप्राणहरण वाराही वीर्यनन्दिता। कामेश्वर मुखालोक कल्पित श्रीगणेश्वरा। महागणेश निर्भिन्न विघ्न यन्त्र प्रहर्षिता। भण्डासुरेन्द्र निर्मुक्त शस्त्र प्रत्यस्त्र वर्षिणी। कराङ्गुलिनखोत्पन्न नारायण दशाकृतिः। महापाशुपतास्त्राग्नि निर्दग्धासुरसैविका। कामेश्वरास्त्र निर्दग्ध सबण्डासुरशून्यका। ब्रह्मोपेन्द्र महेन्द्रादि देव संस्तुत वैभवा। हरनेत्राग्नि सन्दग्ध काम सञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैक स्वरूप मुख पङ्कजा। कण्ठादः मध्यकूटस्वरूपिणी। शक्तिकूटैकतापन्न कट्यधो भागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रय कळेबरा। कुलामृतैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचार तत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थि विभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थि विभेदिनी। आज्ञाचक्रान्तराळस्था रुद्रग्रन्थि विभेदिनी। सहस्राराम्बुजारूढा सुधा साराभिवर्षिणी। तटिल्लता समरुचि षट्चक्रोपरि संस्थिता। महाशक्तिः कुण्डलिनी बिसतन्तुतनीयसी। भवानी भावनागम्या भवारण्यकुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्त सौभाग्यदायिनी। भक्तप्रिया भक्तिगम्या भक्तिवस्या भयापहा। शाम्भवी शारदाराध्या सर्वाणी शर्मदायिनी। शाङ्करी श्रीकरी साध्वी शरश्चन्द्रनिभानना। शातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवध्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। नीरागारागमधिनी निर्मदा मदनाशिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनाशिनी। निर्ममा ममता हन्त्री निष्पापा पापनाशिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निःसंशया संशयज्ञी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्गमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचार शमनी दोषवर्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवर्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी। माहेश्वरी महादेवी महालक्ष्मी दृढप्रिया। महारूपा महापूज्या महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महैश्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगीश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वर महाकल्प महाताण्डव साक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ट्युपचाराढ्या चतुष्षष्टिकलामयी महाचतुष्षष्टिकोटियोगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागसमप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानघनरूपिणी ध्यानध्यातृध्येयरूपा धर्मा धर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तिरोधानकरीश्वरी सदा शिवानुग्रहदा पञ्चकृत्यपरायणा भानुमण्डलमध्यस्था भैरवी भगमालिनी पद्मासना भगवती पद्मनाभसहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावलिः सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्मकेट जननी वर्णाश्रमविधायिनी निजाज्ञारूप निगमा पुण्या पुण्यफलप्रदा श्रुति श्रीमन्त सिन्दूरी कृतपादाब्जधूलिका सकलागम सन्दोह सुक्ति सम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्र सेविता नारायणी नादरूपा नामरूपविवर्जिता ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणी रस्या रणत्किङ्किणी मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसघ्नी रामा रमणलम्पटा काम्या कामकलारूपा कदम्बकुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिविनुर्मुक्ता क्षेत्रपालसमर्जिता विजया विमला वन्द्या वन्दारुजनवत्सला वाग्वादिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचिनी संहृता शेषपाषाण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्तप्त समाह्लादवचन्द्रिका तरुणी तापसाराढ्या तनुमज्जा तमोपहा चितिस्तत्पदलक्ष्यार्था चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्माद्यानन्दसन्ततिः परा प्रत्यक्तिरूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररस सम्पूर्णा जया जालन्धरस्थिता ओड्यानपीठनिलया बिन्दुमण्डलवासिनी रहो यागक्रमाराध्या रहस्तर्पणतर्पिता सद्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिका रूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयन कुमुदाह्लाद कौमुदी भक्तहार्दतमो भेद भानुमद्भानुसन्ततिः शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता अप्रमेया स्वप्रकाशा मनोवाचानगोचरा चिच्छक्तिश्चेतना रूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता निस्सीम महिमा नित्य यौवना मदशालिनी मदघूर्णित रक्ताक्षी मदपाटलगण्डभूः चन्दनद्रवदिग्धाङ्गी चाम्पेय कुसुमप्रिया कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी कुलकुण्डालया कौलमार्गतत्परसेविता कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्धृतिः शान्ति स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी तेजोवती त्रिनयना लोलाक्षी कामरूपिणी मालिनी हंसिनी माता मलयाचलवासिनी सुमुखी नलिनी सुभ्रू शोभना सुरनायिका कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी विशुद्धचक्रनिलया रक्तवर्णा त्रिलोचना खट्वाङ्गादिप्रहरणा वदनैकसमन्विता पायसान्नप्रिया तत्स्था पशुलोकभयङ्करी अमृतादिमहाशक्ति संवृता डाकिनीश्वरी अनाहताब्जनिलया श्यामा भावदनद्वया दंष्ट्रोज्ज्वलादिमालादिधरा रुधिरसंस्थिता कालरात्र्यादिशक्त्याघवृता सिद्धोधनप्रिया महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी मणिपूराब्जनिलया वदनत्रय संयुता वज्राधिकायुधोपेता डामर्यादिभिरावृता रक्तवर्णा मांसनिष्ठा गुणा न प्रीतमानसा समस्त भक्त सुखदा लाकिन्यम्बा स्वरूपिणी स्वादिष्टानाम्बुजगता चतुर्वक्त्र मनोहरा शूलाध्यायुध सम्पन्ना पीतवर्णातिगर्विता मेधोनिष्ठा मधुप्रीता बन्दिन्यादिसमन्विता दध्यन्नासक्त हृदया काकिनी रूपधारिणी मूलाधाराम्बुजारूढा पञ्चवक्त्रास्ति संस्थिता अङ्कुशादिप्रहरणा वरदादिनिषेविता मुद्गोधनासक्तचित्ता साकिन्यम्बा स्वरूपिणी आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना मज्जा संसा हंसवती मुख्यशक्तिसमन्विता हरिद्रानैकरसिका हाकिनी रूपधारिणी सहस्रदल पद्मस्था सर्ववर्णोपशोभिता सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी सर्वोदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी स्वाहा स्वधा मतिर्मेधा श्रुतिस्मृतिरनुत्तमा पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना पुलोमजार्जिता बन्धमोचनी बन्धुरालका विमर्शरूपिणी विद्या वियदादि जगत्प्रसूः सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी कात्यायिनी कालहन्त्री कमलाक्षनिषेविता ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी नित्यतृप्ता भक्तनिधिर्नियन्त्री निखिलेश्वरी मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी माध्वीपानालसा मत्ता मातृका वर्णरूपिणी महाकैलासनिलया मृणाल मृदुदोर्लता महनीया दयामूर्तिर्महासाम्राज्यशालिनी आत्मविद्या महाविद्या श्रीविद्या कामसेविता श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका कटाक्षकिङ्करी भूतकमला कोटिसेविता स्थिरस्थिता चन्द्रनिभा फालस्तेन्द्रधनुः प्रभा हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी दरान्दोलित दीर्घाक्षी दरहासोज्ज्वलोन्मुखी गुरुमूर्तिर्गुणनिधि गोमाता गहजन्मभूः देवेशी दण्डनीतिस्था दहराकाशरूपिणी प्रतिपन्मुख्यराकान्ततिथिमण्डलपूजिता कलात्मिका कलानाथा काव्यालापविनोदिनी सचामररमावाणी सव्यदक्षिणसेविता आदिशक्तिरमेयात्मा परमा पावनाकृतिः अनेककोटिब्रह्माण्ड जननी दिव्यविग्रहा क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्या त्रिमूर्तिस्त्रिदशेश्वरी त्र्यक्षरी दिव्यगन्धाढ्या सिन्धूरतिलकाञ्चिता उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी लोपामुद्रार्चिता लीला क्लप्तब्रह्माण्डमण्डला अदृश्यादृश्यरहिता विज्ञात्री वेद्यवर्जिता योगिनी योगदा योग्या योगानन्दा युगन्धरा इच्छाशक्ति ज्ञानशक्ति क्रियाशक्ति स्वरूपिणी सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी अष्टमूर्तिरजा जैत्री लोकयात्रा विधायिनी एकाकिनी भूमरूपा निर्द्वैताद्वैतवर्जिता अन्नदा वसुधा वृद्धा ब्रह्मात्मैक्यस्वरूपिणी बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया भाषारूपा बृहत्सेना भावा भावविवर्जिता सुखाराध्या शुभकरी शोभना सुलभा गतिः राजराजेश्वरी राज्यदायिनी राज्यवल्लभा राजतृपा राजपीठ निवेशित निजाश्रिता राजलक्ष्मी कोशनाथा चतुरङ्ग बलेश्वरी साम्राज्यदायिनी सत्यसन्धा सागर मेखला दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी सर्वोपाधि विनिर्मुक्ता सदा शिवपतिव्रता सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी कुलोत्तीर्णा भगाराध्या माया मधुमती मही गणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी सनकादि समाराध्या शिवज्ञानप्रदायिनी चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी नाम पारायण प्रीता नन्दी विद्यानटेश्वरी मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता भवदा वसुधा वृष्टिः पापारण्यदवानला दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा भाग्याब्धिचन्द्रिका भक्तचित्तकेकि घना घना रोगपर्वतदम्बोळि मृत्युदारुकुठारिका महेश्वरी महाकाली महाग्रासा महाशना अपर्णा चण्डिका चण्डमुण्डा सुरनिषूदिनी क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी त्रिवर्गधात्री सुभगा त्रयम्बका त्रिगुणात्मिका स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता दुराराध्या दुराधर्षा पाटली कुसुमप्रिया महती मेरुनिलया मन्दार कुसुमप्रिया वीराराध्या विराड्रूपा विरजा विश्वतोमुखी प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी मार्ताण्ड भैरवाराध्या मन्त्रिणी न्यस्तराज्यधूः त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा सत्यज्ञानानन्दरूपा सामरस्य परायणा कपर्दिनी कलामाला कामदुःखामरूपिणी कलानिधिः काव्यकला रसज्ञा रससेवदिः पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा परञ्ज्योतिः परन्धाम परमाणुः परात्परा पाशहस्ता पाशहन्त्री परमन्त्रविभेदिनी मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका सत्यव्रता सत्यरूपा सर्वान्तर्यामिनी सती ब्रह्माणि ब्रह्मजननी बहुरूपा बुधार्चिता प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी विशृङ्खला विविक्तस्था वीरमाता वियत्प्रसूः मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी भावज्ञा भवरोगघ्नी भवचक्रप्रवर्तिनी छन्दस्सारा शास्त्रसारा मन्त्रसारा तलोदरी उदारकीर्तिरुद्दाम वैभवा वर्णरूपिणी जन्म मृत्युजरा तप्त जन विश्रान्तिदायिनी सर्वोपनिषदुद्गुष्टा शान्त्यतीतकलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पनारहिता काष्ठा कान्ता कान्तार्धविग्रहा। कार्यकारणनिर्मुक्ता कामकेलितरङ्गिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षय विनुर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुख समाराध्या बहिर्मुख सुदुर्लभा। त्रयी त्रिवर्ग निलया त्रिस्था त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा रामा सुधा स्मृतिः। संसार पङ्क निर्मग्न समुद्धरण पण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधारा धनाध्यक्षा धनधान्य विवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयो निर्योनि निलया कूटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी। विज्ञानकलना कल्या विदग्धा बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्धस्वरूपिणी। सामगानप्रिया सौम्या सदा शिवकुटुम्बिनी। सव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभाव मधुरा धीरा धीरसमर्चिता। चैतन्यार्घ्य समाराध्या चैतन्यकुसुमप्रिया। सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या धरस्मेरमुखाम्बुजा। कौलिनी केवला नर्घ कैवल्यपददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुति संस्तुत वैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी विरागिनी। प्रगल्भा परमोदारा परामोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुमप्रख्या बाला लीला विनोदिनी। सुमङ्गली सुखकरी सुवेषाढ्या सुवासिनी। सुवासिन्यर्चन प्रीता शोभना शुद्धमानसा। बिन्दुतर्पण सन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनघाद्भुत चारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी। अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालवोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललिता देव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्य संवादे श्रीललिता रहस्य नाम साहस्रस्तोत्रकथनं नाम द्वितीयोऽध्यायः समाप्तः। अथ श्रीललिता सहस्रनामस्तोत्रफलस्तुतिः। इत्येतन्नाम साहस्रं कथितं ते घटोद्भव। रहस्यानां रहस्यं च ललिता प्रीतिदायकम्। सर्वापमृत्युशमनं कालमृत्युनिवारणं। सर्वज्वरार्तिशमनं दीर्घायुष्यप्रदायकम्। अनेन सदृशं स्तोत्रं न भूतं न भविष्यति। सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनं। पुत्रप्रदमपुत्राणां पुरुषार्थप्रदायकम्। इदं विशेषात् श्रीदेव्याः स्तोत्रं प्रीतिविधायकम्। जपे नित्यं प्रयत्नेन ललितोपास्ति तत्परः। प्रातः स्नात्वा विधानेन सन्ध्याकर्म समाप्य च पूजागृहं ततो गत्वा चक्रराजं समर्चयेत्। विद्यां जपेत् सहस्रं वा 300 शतमेव वा। रहस्यं नाम साहस्रम् इदं पश्चात् पठे नरः। जन्म मध्ये सकृच्छापि य एतत् पठते सुधीः। तस्य पुण्यफलं वक्ष्ये शृणु त्वं कुम्भसम्भव। गङ्गादि सर्वतीर्थेषु यस्नायात् कोटिजन्मसु। कोटिलिङ्गप्रतिष्ठां च यः कुर्यादविमुक्तके। कुरुक्षेत्रे च यो दद्यात् कोटिवारं रविग्रहे। कोटि सुवर्णभाराणां श्रोत्रियेषु द्विजन्मसु। यः कोटिं हयमेधानाम् आहरेद्गाङ्गरोधसि। आचरेत् कूपकोटिर्यो निर्जले मरुभूतले। दुर्भिक्षे यः प्रतिदिनं कोटि ब्राह्मण भोजनम्। श्रद्धया परया कुर्यात् सहस्रं परिवत्सरान्। तत्पुण्यं कोटिगुणितं भवेत् पुण्यमनुत्तमम्। रहस्य नाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात्। रहस्य नाम साहस्रे नामैकमपि यः पठेत्। तस्य पापानि नश्यन्ति महान्त्यपि न संशयः। नित्यकर्माननुष्ठानात् निषिद्धकरणादपि यत्पापं जायते पुंसां तत्सर्वं नश्यति ध्रुवम्। बहुनात्र किमुक्तेन शृणु त्वं कुम्भसम्भव। अत्रैकनाम्नो या शक्तिः पातकानां निवर्तने। तन्निवर्त्यमहं कर्तुं नालं लोकाश्चतुर्दश। यस्त्यक्त्वा नाम साहस्रं पापहानिमभीप्सति। स हि शीतनिवृत्त्यर्थं हिमशैलं निषेवते। भक्तो यकीर्तये नित्यम् इदं नाम सहस्रकम्। तस्मै श्रीललिता देवी प्रीताभीष्टं प्रयच्छति। अकीर्तयन्निदं स्तोत्रं कथं भक्तो भविष्यति। नित्यं सङ्कीर्तनाशक्तः कीर्तयेत् पुण्यवासरे। सङ्क्रान्तौ विषवे चैव स्वजन्मत्रितये नवम्यां वा चतुर्दश्यां सीतायां शुक्रवासरे। कीर्तये नाम साहस्रं पौर्णमास्यां विशेषतः। पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकाम्। पञ्चोपचारैः सम्पूज्य पठे नाम सहस्रकम्। सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यं च विन्दति। अयम् आयुष्करो नाम प्रयोगः कल्पचोदितः। ज्वरार्तिं शिरसि स्पृष्ट्वा पठे नाम सहस्रकम्। तत्क्षणात् प्रशमं याति शिरस्तोदो ज्वरोऽपि च। सर्वव्याधिनिवृत्त्यर्थं स्पृष्ट्वा भस्म जपेदिदम्। तद्भस्मधारणादेव नश्यन्ति व्याधयक्षणात्। जलं सम्रञ्च्य कुम्भस्थं नाम साहस्रतो मुने। अभिषिञ्चेत् ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात्। सुधासागरमध्यस्थां ध्यात्वा श्रीललिताम्बिकाम्। यः पठे नाम साहस्रं विषं तस्य विनश्यति। वन्ध्यानां पुत्रलाभाय नाम साहस्रमन्त्रितम्। नवनीतं प्रदद्यातु पुत्रलाभं भवेद्ध्रुवम्। देव्याः पाशेन सम्बद्धाम् आकृष्णामङ्कुशेन च। ध्यात्वा भीष्टां स्त्रियं रात्रौ जपे नाम सहस्रकम्। आयाति स्वसमीपं सा यद्यप्यन्तः पुरङ्गता। राजाकर्षणकामश्चेद् राजा वसददिङ्मुखः। त्रिरात्रं यः पठेदेतत् श्रीदेवी ध्यानतत्परः। स राजा पारवस्येन तुरङ्गं वामतङ्गजम्। आरुह्यायाति निकटं दासवत् प्रणिपत्य च। तस्मै राज्यं च कोशं च ददात्येव वशङ्गतः। रहस्य नाम साहस्रं यः कीर्तयति नित्यशः। तन्मुखालोकमात्रेण मुह्ये लोकत्रयं मुने। यस्विदं नाम साहस्रं सकृत् पठति भक्तिमान्। तस्य ये शत्रवस्तेषां निहन्ति शरभेश्वरः। यो वाभिचारं कुरुते नाम साहस्रपाठके। निर्वर्त्य तत्क्रियां हन्यात् तं वै प्रत्यङ्गिरा स्वयम्। ये क्रूरदृष्ट्या वीक्षन्ते नाम साहस्रपाठकम्। तासन्धान् कुरुते क्षिप्रं स्वयं मार्ताण्डभैरवः। धनं यो हरते चोरो नाम साहस्रजापिनः। यत्र यत्र स्थितं वापि क्षेत्रपालो निहन्ति तम्। विद्यासु कुरुते वादं यो विद्वान् नाम जापिना। तस्य वाक्सम्भनं सद्यः करोति न कुलेश्वरी। यो राजा कुरुते वैरं नाम साहस्रजापिना चतुरङ्गबलं तस्य दण्डिनी संहरे स्वयं। यः पठे नाम साहस्रं षण्मासं भक्ति संयुतः लक्ष्मीश्चाञ्चल्यरहिता सदा तिष्ठति तद्गृहे। मासमेकं प्रतिदिनं त्रिवारं यः पठे नरः भारती तस्य जिह्वाग्ररङ्गे नृत्यति नित्यशः। यस्वैकवारं पठति पक्षमात्रमतन्द्रितः मुह्यन्ति कामवशगा मृग्याक्षस्तस्य वीक्षणात्। यः पठे नाम साहस्रं जन्म मध्ये सकृन्नरः तद्दृष्टिगोचराः सर्वे मुच्यन्ते सर्वकिल्बिषैः। यो वेत्ति नाम साहस्रं तस्मै देयं द्विजन्मने अन्नं वस्त्रं धनं धान्यं नान्येभ्यस्तु कदाचन। श्रीमन्त्रराजं यो वेत्ति श्रीचक्रं यः समर्चति यः कीर्तयति नामानि तं सत्पात्रं विदुर्बुधाः। तस्मै देयं प्रयत्नेन श्रीदेवी प्रियमिच्छता न कीर्तयति नामानि मन्त्रराजं न वेत्ति यः। पशुतुल्यः स विज्ञेयः तस्मै दत्तं निरर्धकम्। परीक्ष विद्या विदुषस्तेभ्यो दद्याद्विचक्षणः। श्रीमन्त्रराजसदृशो यथा मन्त्रो न विद्यते। देवता ललिता तुल्या यथा नास्ति घटोद्भवा। रहस्य नाम साहस्रतुल्या नास्ति तथा स्तुतिः। लिखित्वा पुस्तके यस्तु नाम साहस्रमुत्तमम्। समर्चयेत् सदा भक्त्या तस्य तुष्यति सुन्दरी। बहुनात्र किमुक्तेन शृणु त्वं कुम्भसम्भवा। नानेन सदृशं स्तोत्रं सर्वतन्त्रेषु विद्यते। तस्मादुपासको नित्यं कीर्तयेदिदमादरात्। येभिर्नाम सहस्रैस्तु श्रीचक्रं योचयेत् सकृत्। पद्मैर्वा तुलसीपत्रैः कल्हारैर्वा कदम्बकैः चम्पकैर्जातिकुसुमैः मल्लिकाकरवीरकैः उत्पलैर्बिल्वपत्रैर्वा कुन्दकेसरपाटलैः अन्यैः सुगन्धिकुसुमैः केतकी माधवीमुखैः तस्य पुण्यफलं वक्तुं न शक्नोति महेश्वरः। सावेत ललिता देवी स्वचक्रार्जनजं फलम्। अन्ये कथं विजानीयुः ब्रह्माद्या स्वल्पमेधसः। प्रतिमासं पौर्णमास्यां येभिर्नाम सहस्रकैः रात्रौ यश्चक्रराजस्ताम् अर्चयेत् परदेवताम्। स एव ललिता रूपः सद्रूपा ललिता स्वयं। न तयोर्विद्यते भेदो भेदकृत्वा प्रकृद्भवेत्। महानवम्या यो भक्तः श्रीदेवीं चक्रमध्यगाम् अर्चये नाम साहस्रैस्तस्य मुक्तिः करे स्थिता। यस्तु नाम सहस्रेण शुक्रवारे समर्चयेत् चक्रराजे महादेवीं तस्य पुण्यफलं शृणु। सर्वान् कामानवाप्नोति सर्वसौभाग्यसंयुतः। पुत्रपौत्रादिसंयुक्तो भुक्ता भोगान्यदीप्सितान्। अन्ते श्रीललिता देव्या सायुज्यमतिदुर्लभम्। प्रार्थनीयं शिवाद्यैश्च प्राप्नोत्येव न संशयः। यः सहस्रं ब्राह्मणानां येभिर्नाम सहस्रकैः समर्च्य भोजयेद्भक्त्या पायसापोपषड्रसैः तस्मै प्रीणाति ललिता स्वसाम्राज्यं प्रयच्छति। न तस्य दुर्लभं वस्तु त्रिषु लोकेषु विद्यते। निष्कामः कीर्तयेद्यस्तु नाम साहस्रमुत्तमम्। ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात्। धनार्थी धनमाप्नोति यशोर्थी चाप्नुयाद्यशः। विद्यार्थी चाप्नुयाद्विद्यां नाम साहस्रकीर्तनात्। नानेन सदृशं स्तोत्रं भोगमोक्षं प्रदं मुने। कीर्तनीयमिदं तस्माद् भोगमोक्षार्थिभिर्नरैः। चतुराश्रयनिष्ठैश्च कीर्तनीयमिदं सदा। स्वधर्मसमनुष्ठानवैकल्यपरिपूर्तये कलौ पापैकबहुले धर्मानुष्ठानवर्जिते। नाम सङ्कीर्तनं मुक्त्वा नृणानान्यत्परायणम्। लौकिकाद्वचनान् मुख्यं विष्णुनामानुकीर्तनम्। विष्णुनाम सहस्राच्च शिवनामैकमुत्तमम्। शिवनाम सहस्राच्च देव्या नामैकमुत्तमम्। देवी नाम सहस्राणि कोटिशः सन्ति कुम्भजा। तेषु मुख्यं दशविधं नाम साहस्रमुच्यते। गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दशा। गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दशा। गङ्गा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दशा। रहस्य नाम साहस्रं मुख्यं दशसुते स्वती तस्मात् सङ्कीर्तये नित्यं कलिदोष निवृत्तये। मुख्यं श्रीमातृनामेति न जानन्ति विमोहिताः। विष्णुनाम परा केचित् शिवनाम परा परे न कश्चिदपि लोकेषु ललिता नाम तत्परः। येनान्यदेवता नाम कीर्तितं जन्म कोटिषु तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने। चरमे जन्मनि यथा श्रीविद्योपासको भवेत् नाम साहस्रपाठश्च तथा चरम जन्मनि। यथैव विरला लोके श्रीविद्याचारवेदिनः तथैव विरला लोके नाम साहस्रपाठकाः। मन्त्रराजजपश्चैव चक्रराजार्चनं तथा रहस्य नाम पाठश्च नाल्पस्य तपसः फलम्। अपठन्नाम साहस्रं प्रीणयेद्यो महेश्वरीम् स चक्षुषा विना रूपं पश्येदेव विमूढधीः। रहस्य नाम साहस्रं त्यक्त्वाय सिद्धिकामुकः स भोजनं विना नूनं क्षुन्निवृत्तिमभीप्सति। यो भक्तो ललिता देव्या सन्नित्यं कीर्तयेदिदम् नान्यथा प्रीयते देवी कल्पकोटिशतैरपि। तस्माद्रहस्य नामानि श्रीमातुः प्रियतः पठेत्। इति ते कथितं स्तोत्रं रहस्यं कुम्भसम्भवा। नाविद्या वेदिने ब्रूयात् नाभक्ताय कदाचन। यथैव गोप्या श्रीविद्या तथा गोप्यमिदं मुने। पशुतुल्येषु न ब्रूयात् जनेषु स्तोत्रमुत्तमम्। यो ददाति विमूढात्मा श्रीविद्यारहिताय च तस्मै कुप्यन्ति योगिन्यो सोऽनर्धं सुमहास्मृतः। रहस्य नाम साहस्रं तस्मात् सङ्गोपयेदिदम्। स्वातन्त्र्येण मया नोक्तं तवापि कलशोद्भवा। ललिता प्रेरणेनैव मयोक्तं स्तोत्रमुत्तमम्। कीर्तनीयमिदं भक्त्या कुम्भयोने निरन्तरम्। तेन तुष्टा महादेवी तवाभीष्टं प्रदास्यति। इत्युक्त्वा श्रीहयग्रीवः ध्यात्वा श्रीललिताम्बिकाम् आनन्दमग्नः हृदयः सज्जः पुलकितो भवतु। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्य संवादे श्रीललिता रहस्य नाम सहस्रफलनिरूपणं नाम तृतीयोऽध्यायः समाप्तः।